येनेदं भूतं भुवनं भविष्यत्। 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 परिगृहीतममृतेन सर्वम्। परिगृहीतममृतेन सर्वम्। परिगृहीतममृतेन सर्वम्। परिगृहीतममृतेन सर्वम्। परिगृहीतममृतेन सर्वम्। परिगृहीतममृतेन सर्वम्। येनेदं भूतं भुवनं भविष्यत्। परिगृहीतममृतेन सर्वम्। येन यज्ञस्त्रायते सप्तहोता। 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 तन्मे मनः शिवसङ्कल्पमस्तु। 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 येन यज्ञस्त्रायते सप्तहोता। तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माणि प्रचरन्ति धीरा। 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 यतो वाचा मनसा चारुयन्ति। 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 येन कर्माणि प्रचरन्ति धीरा। यतो वाचा मनसा चारुयन्ति। यत्सम्मितं मनः सञ्चरन्ति। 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 तन्मे मनः शिवसङ्कल्पमस्तु। यत्सम्मितं मनः सञ्चरन्ति। तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो। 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 यज्ञे कृण्वन्ति वितधेषु धीराः। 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 येन कर्माण्यपसो मनीषिणो। यज्ञे कृण्वन्ति वितधेषु धीराः। यदपूर्वं यक्ष्ममन्तं प्रजानां। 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 तन्मे मनः शिवसङ्कल्पमस्तु। यदपूर्वं यक्ष्ममन्तं प्रजानां। तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च। यत्। प्रज्ञानमुत चेतो धृतिश्च यत् प्रज्ञानमुत चेतो धृतिश्च यत् प्रज्ञानमुत चेतो धृतिश्च यत् प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यज्ज्योतिरन्तरमृतं प्रजासु यज्ज्योतिरन्तरमृतं प्रजासु यज्ज्योतिरन्तरमृतं प्रजासु यज्ज्योतिरन्तरमृतं प्रजासु यत् प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। सुषारधिरश्वानि वयं मनुष्यान् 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 नेनियुते पशुभिर्वाजिनीवान् नेनियुते पशुभिर्वाजिनीवान् नेनियुते पशुभिर्वाजिनीवान् नेनियुते पशुभिर्वाजिनीवान् नेनियुते पशुभिर्वाजिनीवान् सुषारधिरश्वानि वयं मनुष्यान् नेनियुते पशुभिर्वाजिनीवान् सुषारधिरश्वानि वयं मनुष्यान् नेनियुते पशुभिर्वाजिनीवान् हृत्प्रतिष्ठं यदचरं यविष्ठं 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 तन्मे मन शिवसङ्कल्पमस्तु। हृत्प्रतिष्ठं यदचरं यविष्ठं तन्मे मन शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजोगुंषि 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 यस्मिन् प्रतिष्ठारधानाभा विभाराः प्रतिष्ठारधानाभा विभाराः प्रतिष्ठारधानाभा विभाराः प्रतिष्ठारधानाभा विभाराः प्रतिष्ठारधानाभा विभाराः यस्मिन् ऋचः सामयजोगुंषि यस्मिन् प्रतिष्ठारधानाभा विभाराः यस्मिन् ऋचः सामयजोगुंषि यस्मिन् प्रतिष्ठारधानाभा विभाराः यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानान् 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 तन्मे मन शिवसङ्कल्पमस्तु। यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मन शिवसङ्कल्पमस्तु। यदत्र षष्ठं त्रिशतगुं सुवीर्यं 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 यज्ञस्य गुह्यं नवनावमायं यज्ञस्य गुह्यं नवनावमायं यज्ञस्य गुह्यं नवनावमायं यज्ञस्य गुह्यं। गुह्यं नवनावमायं यज्ञस्य गुह्यं नवनावमायं यदत्र षष्ठं त्रिशतगुं सुवीर्यं यज्ञस्य गुह्यं नवनावमायं 10 5 30 यत्परं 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 तन्मे मनः शिवसङ्कल्पमस्तु 10 5 30 यत्परं तन्मे मनः शिवसङ्कल्पमस्तु। यज्जाग्रतो दूरमुदैतु सर्वं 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 तत्सुप्तस्य तथैवेति तत्सुप्तस्य तथैवेति तत्सुप्तस्य तथैवेति तत्सुप्तस्य तथैवेति तत्सुप्तस्य तथैवेति। यज्जाग्रतो दूरमुदैतु सर्वं तत्सुप्तस्य तथैवेति। दूरङ्गमं ज्योतिषां ज्योतिरेकं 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 तन्मे मनः शिवसङ्कल्पमस्तु। दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु।